गतैर्माणिक्यत्वम् गगनमणिभिः सान्द्रघटितम् किरीटम् ते हैमम् हिमगिरिसुते कीर्तयति यः। स नीडे यच्छायाच्छुरणशबलम् चन्द्रशकलम् धनुःशौनासीरम् किमिति न निबध्नाति धिषणाम्। धुनोतु ध्वान्तम् नः तुलितदलितेन्देवरवनम् घनस्निग्धश्लक्ष्णम् चिकुरनिकुरुम्बम् तव शिवे। यदीयम् सौरभ्यम् सहजमुपलब्धुम् सुमनसो वसन्त्यस्मिन्मन्ये बलमथनवाटी विटपिनाम्। तनोतु क्षेमम् नः तव वदन सौन्दर्यलहरी परीवाहस्रोतः सरणिरिव सीमन्तसरणिः। वहन्ती सिन्दूरम् प्रबलकबरी भारतिमिरद्विषाम् वृन्दैर्बन्दीकृतमिव नवीनार्ककिरणम्। अरालैः स्वाभाव्यात् अलिकलभसश्रेभिरलकैः परीतन्ते वक्त्रम् परिहसति पङ्केरुहरुचिम्। दरस्मेरे यस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहन चक्षुर्मधुलिहः। ललाटम् लावण्यद्वितिविमलमाभाति तव यत् द्वितीयम् तन्मन्ये मकुटघटितम् चन्द्रशकलम्। विपर्यासन्यासात् उभयमपि सम्भूय च मिथः सुधालेपस्यूतिः परिणमति राकाहिमकरः। भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनि त्वदीये नेत्राभ्याम् मधुकररुचिभ्याम् धृतगुणम्। धनुर्मन्ये सव्ये तरकरगृहीतम् रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे। अहःसूते सव्यम् तव नयनमर्कात्मकतया त्रियामाम् वामन्ते सृजति रजनीनायकतया। तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्याम् दिवसनिशयोरन्तरचरीम्। विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधाराधारा किमपि मधुरा भोगवतिका। अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवम् तत्तन्नाम व्यवहरणयोग्या विजयते। कवीनाम् सन्दर्भस्तबकमकरन्दैकरसिकम् कटाक्षव्याक्षेपभ्रमरकलभौ कर्णयुगलम्। अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गात् अलिकनयनम् किञ्चिदरुणम्। शिवे शृङ्गारार्द्रा तदितरजने कुत्सनपरा सरोषा गङ्गायाम् गिरिशचरिते विस्मयवती। हराहिभ्यो भीता सरसिरुह सौभाग्यजयिनी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा। गते कर्णाभ्यर्णम् गरुत इव पक्ष्माणि दधति पुराम्भेत्तुश्चित्तप्रशमरसविद्रावणफले। इमे नेत्रे गोत्राधरपति कुलोत्तंसकलिके तवाकर्णाकृष्टस्मरशरविलासं कलयतः। विभक्तत्रैवर्ण्यम् व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्रत्रितयमिदमीशानदयिते। पुनः स्रष्टुम् देवान् द्रुहिणहरिरुद्रानुपरतान् रजः सत्त्वम् बिभ्रत् तम इति गुणानाम् त्रयमिव। पवित्रीकर्तुम् नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः। न दश्योणो गङ्गा तपनतनयेति ध्रुवममुम् त्रयाणाम् तीर्थानाम् उपनयसि सम्भेदमनघम्। निमेषोन्मेषाभ्याम् प्रलयमुदयम् याति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये। त्वदुन्मेषाज्जातम् जगदिदमशेषम् प्रलयतः परित्रातुम् शङ्के परिहृतनिमेषास्तव दृशः। तवापर्णे कर्णे जपनयनपैशुन्यचकिता निलीयन्ते तोये नियतमनिमेषाशफरिकाः। इयम् च श्रीर्बद्धच्छदपुटकवाटम् कुवलयम् जहाति प्रत्यूषे निशि च विघटय्य प्रविशति। दृशाद्राघीयस्या दरदलितनीलोत्पलरुचा दवीयांसं दीनम् स्नपय कृपया मामपि शिवे। अनेनायम् धन्यो भवति न च ते हानिरियता वने वा हर्म्ये वा समकरनिपातो हिमकरः। अरालन्ते पाले युगलमगराजन्यतनये न केशामाधत्ते कुसुमशरकोदण्डकुतुकम्। तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति शरसन्धानधिषणाम्। स्फुरद्गण्डाभोगप्रतिफलितताटङ्कयुगलम् चतुश्चक्रम् मन्ये तव मुखमिदम् मन्मथरथम्। यमारुह्यद्रुह्यत्यवनिरथमर्केन्दुचरणम् महावीरो मारः प्रमथपतये सज्जितवते। सरस्वत्याः सूक्तीः अमृतलहरी कौशलहरीः पिबन्त्याः शर्वाणि श्रवणचुलुकाभ्यामविरलम्। चमत्कारश्लाघा चलितशिरसः कुण्डलगणो झणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते। असौ नासावंशः तुहिनगिरिवंशध्वजपटि त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्तः शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासाम् बहिरपि च मुक्तामणिधरः। प्रकृत्या रक्तायाः तव सुदति दन्तच्छदरुचेः प्रवक्ष्ये सादृश्यम् जनयतु फलम् विद्रुमलता। न बिम्बम् त्वद्बिम्बप्रतिफलनरागादरुणितम् तुलामध्यारोढुम् कथमिव विलज्जेत कलया। स्मितज्योत्स्नाजालम् तव वदनचन्द्रस्य पिबताम् चकोराणामासीत् अतिरसतया चञ्चुजडिमा। अतस्ते शीतांशोः अमृतलहरीमाम्लरुचयः पिबन्ति स्वच्छन्दम् निशि निशि भृशं काञ्जिकधिया। अविश्रान्तं पत्युः गुणगणकथाम्रेडनजपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा। यदग्रासीनायाः स्फटिकदृशदच्छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। रणे जित्वा दैत्यान् अपहृतशिरस्त्रैः कवचिभिः निवृत्तैश्चण्डांशत्रिपुरहरनिर्माल्यविमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मातः तव वदनताम्बूलकबलाः। विपञ्चा गायन्ते विविधमपदानं पशुपतेः त्वयारब्धे वक्तुम् चलितशिरसा साधुवचने। तदीयैर्माधुर्यैः अपलपिततन्त्रे कलरवाम् निजां वीणां वाणी निचुलयति चोलेन निभृतम्। कराग्रेण स्पृष्टम् तुहिनगिरिणा वत्सलतया गिरीशेनोदस्तम् मुहुरधरपानाकुलतया। करग्राह्यं शम्भोः मुखमुकुरवृन्तम् गिरिसुते कथं कारं ब्रूमः तव चुबुकमौपम्यरहितम्। भुजाश्लेषान्नित्यम् पुरदमयितुः कण्टकवती तव ग्रीवाधत्ते मुखकमलनालश्रियमियम्। स्वतश्वेताकालागरुबहुलजम्बालमलिना मृणालीलालित्यम् वहति यदधोहारलतिका। गले रेखास्तिस्र गतिगमकगीतैकनिपुणे विवाहव्यानद्धप्रगुणगुणसङ्ख्या प्रतिभुवः। विराजन्ते नानाविधमधुररागाकरभुवाम् त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते। मृणाली मृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिज भवस्तौति वदनैः। नखेभ्यः सन्त्रस्यन् प्रथममथनादन्धकरिपोः चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया। नखानाम् उद्योतैः नवनलिनरागं विहसताम् कराणां ते कान्तिं कथय कथयामः कथमुमे। कयाचिद्वा साम्यं भजतु कलया हन्तकमलम् यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम्। समं देवि स्कन्दद्विपवदनपीतं स्तनयुगम् तवेदं नः खेदं हरतु सततं प्रस्नुतमुखम्। यदालोक्याशङ्काकुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति। अमूते वक्षोजौ अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसि नः। पिबन्तौ तौ यस्मात्। अविदितवधूसङ्गरसिकौ कुमारावद्यापि द्विरदवदनक्रौञ्चदलनौ। वहत्यम्बस्तम्बे रमदनुजकुम्भप्रकृतिभिः समारब्धां मुक्तामणिभिरमलां हारलतिकाम्। कुचाभोगो बिम्बाधररुचिभिरन्तः शबलिताम् प्रतापव्यामिश्राम् पुरदमयितुः कीर्तिमिव ते। तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव। दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानाम् अजनिकमनीयः कवयिता। हरक्रोधज्वालावलिभिरवलीढेन वपुषा गभीरे तेनाभी सरसि कृतसङ्गो मनसिजः। समुत्तस्थौ तस्मात् अचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति। यदेतत्कालिन्दी तनुतरतरङ्गाकृतिशिवे कृशे मध्ये किञ्चित् जननि तव तद्भाति सुधियाम्। विमर्दादन्योन्यम् कुचकलशयोरन्तर्गतम् तनूभूतं व्योम प्रविशदिव नाभिं कुहरिणीम्। स्थिरो गङ्गावर्तः स्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमशरतेजोहुतभुजः। रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेः गिरिशनयनानां विजयते। निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्तेर्नारीतिलकशनकैस्त्रुट्यत इव। चिरन्ते मध्यस्य त्रुटिततटिनीतीरतरुणा समावस्थास्थेम्नो भवतु कुशलं शैलतनये। कुचौ सद्यस्विद्यत्तटघटितकूर्पासभिदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता। तव त्रातुं भङ्गात् अलमिति वलग्नं तनुभुवा त्रिधानद्धं देवि त्रिवलिलवली वल्लिभिरिव। गुरुत्वं विस्तारं क्षितिधरपतिः पार्वति निजात् नितम्बादाच्छिद्य त्वयि हरणरूपेण निदधे। अतस्ते विस्तीर्ण गुरुरयमशेषां वसुमतीं नितम्बप्राग्भारः स्थगयति लघुत्वं नयति च। करीन्द्राणां शुण्डान् कनककदलीकाण्डपटलीम् उभाभ्यामूरुभ्याम् उभयमपि निर्जित्य भवति। सुवृत्ताभ्यां पत्युः प्रणतिकठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमसि। पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्घेते विषमविशिखो बाढमकृत। यदग्रे दृश्यन्ते दशशरफलाः पादयुगली नखाग्रच्छद्मानः सुरमकुटशाणैकनिशिताः। श्रुतीनां मूर्धानो दधति तव यौ शेखरतया ममाप्येतौ मातः शिरसि दयया धेहि चरणौ। ययोः पाद्यं पाथः पशुपतिजटाजोटतटिनी ययोर्लाक्षालक्ष्मीः अरुणहरिचूडामणिरुचिः। नमो वाकं ब्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते। असूयत्यत्यन्तम् यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे। मृषा कृत्वा गोत्रस्खलनमथ वैलक्ष्यनमितम् ललाटे भर्तारम् चरणकमले ताडयति ते। चिरादन्तःशल्यम् दहनकृतमुन्मीलितवता तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुणा। हिमानी हन्तव्यम् हिमगिरिनिवासैकचतुरौ निशायाम् निद्राणम् निशिचरमभागे च विशदौ। वरं लक्ष्मीपात्रम् श्रियमतिसृजन्तौ समयिनाम् सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम्। पदन्ते कीर्तीनाम् प्रपदमपदम् देवि विपदाम् कथं नीतं सद्भिः कठिनकमठीकर्परतुलाम्। कथं वा बाहुभ्याम् उपयमनकाले पुरभिदा यदादायन्यस्तम् दृशदि दयमानेन मनसा। नखैर्नाकस्त्रीणाम् करकमलसङ्कोचशशिभिः तरूणाम् दिव्यानाम् हसत इव ते चण्डिचरणौ। फलानि स्वस्थेभ्यः किसलयकराग्रेण ददताम् दरिद्रेभ्यो भद्राम् श्रियमनिशमह्नाय ददतौ। ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् अमन्दम् सौन्दर्यप्रकरमकरन्दम् विकिरति। तवास्मिन्मन्दारस्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणः षट्चरणताम्। पदन्यासक्रीडा परिचयमिवारब्धुमनसः स्खलन्तस्ते खेलम् भवनकलहंसा न जहति। अतस्तेषाम् शिक्षाम् सुभगमणिमञ्जीररणितच्छलादाचक्षाणम् चरणकमलम् चारुचरिते। गतास्ते मञ्चत्वम् द्रुहिणहरिरुद्रेश्वरभृतः शिवस्वच्छच्छाया घटितकपटप्रच्छदपटः। त्वदीयानाम् भासाम् प्रतिफलनरागारुणतया शरीरे शृङ्गारो रसैव दृशाम् दोग्धिकुतुकम्। अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशदुपलशोभाकुचतटे। भृशम् तन्वी मध्ये पृथुरुरसिजारोह विषये जगत्रातुम् शम्भोः जयति करुणा काचिदरुणा। कलङ्कः कस्तूरे रजनिकरबिम्बम् जलमयम् कलाभिः कर्पूरैः मरकतकरण्डम् निबिडितम्। अतस्त्वद्भोगेन प्रतिदिनमिदम् रिक्तकुहरम् विधिर्भूयो भूयो निपीडयति नूनम् तव कृते। पुरा रातेरन्तःपुरमसि ततस्त्वच्चरणयोः सपर्या मर्यादा तरलकरणानामसुलभा। तथा ह्येते नीताः शतमखमुखाः सिद्धिमतुलाम् तव द्वारोपान्तस्थितिभिरणिमाद्याभिरमराः। कलत्रम् वैधात्रम् कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः। महादेवम् हित्वा तव सति सतीनाम चरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः। गिरामाहुर्देवीम् द्रुहिणगृहिणीमागमविदो हरेः पत्नीम् पद्माम् हरसहचरीमद्रितनयाम्। तुरीया कापि त्वम् दुरधिगमनिःसीम महिमा महामाया विश्वम् भ्रमयसि परब्रह्ममहिषि। कदा काले मातः कथय कलितालक्तकरसम् पिबेयम् विद्यार्थी तव चरणनिर्णेजनजलम्। प्रकृत्या मूकानाम् अपि च कविता कारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसताम्। सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यम् शिथिलयति रम्येण वपुषा। चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिख्यम् रसयति रसम् त्वद्भजनवान्। प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपलजललवैरर्घ्यरचना। स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिः तव जननि वाचाम् स्तुतिरियम्। त्वदीयाभिर्वाग्भिः तव जननि वाचाम् स्तुतिरियम्।